ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। सर्वेभ्यो नमः। शास्त्र परिचय वर्गस्य अद्य षष्ठे दिने सर्वेभ्यः स्वागतम्। कठोपनिषदः प्रवेशं वयं कृतवन्तः। ह्यः वयं दृष्टवन्तः विश्वजित् यागं कुर्वन्तं वाजश्रवसं नचिकेताः पृच्छति। तस्य उत्तमः उद्देशः यत् मम पिता यत् कार्यं कुर्वन् अस्ति तेन कारणेन तस्य हितं स्यात्, नो चेत् अनन्दानामते लोका तान् स गच्छति। सः अन्यान् लोकान् गच्छति। स्वर्गम् अपेक्ष्य सः यत् कुर्वन् अस्ति तत् कर्तुं न शक्नोति। अतः सः पृच्छति, अतः कस्मै मां दास्यसि? द्वितीयं तृतीयं तं होवाच, कुपितः पिता मृत्यवे त्वा ददामि इति वदति। स च मृत्युलोकं गच्छति। मृत्युलोके यमः अनुपस्थितः। यमस्य अनुपस्थितौ दिनत्रयं रात्रित्रयम् अनश्नन् बालः यापयति। प्रत्यागतः यमः तद्दृष्ट्वा दुःखितः तथा च भीतः स्वाहितं स्यात् इति भयेन अपि तं बालं वदति, रात्रित्रयं यदवात्सीर्गृहे मे अनश्नन् ब्रह्मन् अतिथिर्नमस्यः नमस्तेस्तु ब्रह्मन् स्वस्तिमेस्तु तस्मात् प्रति त्रीन् वरान् वृणीष्व इति वरत्रयं पृच्छतु इति। प्रथमं वरं पृच्छति, मम पिता शान्तसङ्कल्पः सुमनाः भवेत्, यदा अहं प्रतिगच्छामि मां स्वागतीकुर्यात् इति। तदा सः अपि तथैव भवतः पिता भवतः गमने भवन्तं स्वागतीकरोति, सः अपि सुखेन शयनं करोति, निद्रां करोति, अतः भवान् चिन्तां विना भवतु इति वदति। तत्र ह्यस्तनश्लोके अष्टमश्लोके कश्चन प्रश्नः पृष्टः आसीत्। आशा प्रतीक्षे संगतं सूनृताञ्च इष्टापूर्ते पुत्रपशूंश्च सर्वान् एतद्वृन्ते पुरुषस्य अल्पमेधसः यस्य अनश्नन् वसति ब्राह्मणो गृहे। तत्र शब्दद्वयम् अस्ति, आशा प्रतीक्षा इति। आशा प्रतीक्षा इत्यस्य अर्थं पृष्टवन्तः आसन्। तत्र प्रकाश तत्र किञ्चित् अग्रे सारयतु, तदा सर्वे द्रष्टुं शक्नुवन्ति। तयोः भाष्यकारेण उक्तः अर्थः सर्वैः अपि द्रष्टुं शक्यते। अग्रे अग्रे गच्छतु। आशा इत्युक्ते अनिर्ज्ञात प्राप्य इष्टार्थ प्रार्थना इत्युक्ते अज्ञातस्य पदार्थस्य वयं कदाचित् इच्छां कुर्मः, सा मया प्राप्तव्या इति इच्छां कुर्मः, तस्य नाम आशा इति अत्र विवरणं कृतमस्ति। प्रतीक्षा इत्युक्ते निर्ज्ञात अग्रे प्रतीक्षा निर्ज्ञात प्राप्य अर्थ प्रतीक्षणम्। अहम् एतम् अंशं जानामि, तद् मया प्राप्तव्यमस्ति इति अहं यस्य प्रतीक्षां करोमि सा एव सामान्य अर्थे एव अस्ति, अत्र अन्य विशेष कोऽपि नास्ति। प्रतीक्षा नाम सा एव अस्ति। एतादृशं एव आशा प्रतीक्षा इति
तत्र वर्णयति। तत्र अग्रिमं स्लैड् प्रति गच्छामः। तत्र अन्यः कश्चन प्रश्नः अपि पृष्टः आसीत्। अग्निविद्यायाः विषये अग्रे गच्छतु। अग्निविद्यायाः विषये तत्र उपासनं कथम् इत्यादि विषये प्रश्नः पृष्टः आसीत्। तत्र एतस्य विवरणम् आगच्छति प्रथमाध्यायस्य तृतीयवल्याम्। एवं सः वर्णनं करोति। श्रेयश्च प्रेयश्च मनुष्यम् एतः क्षम्यतां ऋतं पिबन्तौ सुकृतस्य लोके इति तृतीयवल्याः प्रथमः श्लोकः। तत्र ऋतं पिबन्तौ सुकृतस्य लोके गुहां प्रविष्टौ परमे परार्धे छायातपौ ब्रह्मविदो वदन्ति पंचाग्नयो ये च तृणाचिकेताः इति तत्र पंचाग्निविद्यायाः विषयेपि वदति, तृणाचिकेतसः विषयेपि वदति। अहं तृणाचिकेताः इति विषये अग्रे वदामि। प्रथमं पंचाग्निविद्या का इति तत्र पंच अग्नीनां विषये वर्णनं करोति। प्रत्येकं गृहस्थस्य गृहे भवेयुः इति पंचविधाः अग्नयः तत्र वर्णिताः सन्ति। एकं तु गार्हपत्यम्, आहवनीयं, दक्षिणाग्निः, सभ्यम्, आवसथ्यम् इति पंचविधाः। अत्र नास्ति प्रकाश, अग्रे गच्छतु। अग्रे अस्ति यत् आशा प्रतीक्षे अनन्तरमेव तदस्ति। अत्रैव एतदनन्तरं गार्हपत्यम् इत्युक्ते गृहपतिः इति तत्र गृहस्य परिपालकः यः अग्निः सः गार्हपत्याग्निः इति वर्णितः। आहवनीयम् इत्युक्ते आहुत्यर्थं यस्य अग्नेः उपयोगः क्रियते सः आहवनीय। अत्र नास्ति प्रकाश, अग्रे भवान् यत् कृतवान् तदेव। दक्षिणाग्निः, दक्षिणा इत्युक्ते एकरीत्या सन्तोषः, आनन्दः इत्यर्थः। एषः अग्निः आनन्दं ददाति। सामान्यतया गृहस्य दक्षिणभागे अत्र दक्षिणभागे विद्यमानः अग्निः इत्यतः दक्षिणाग्निः इति उक्तम्। चतुर्थमस्ति सभ्यम् इति, साक्षिरूपेण विद्यमान अग्निः। कर्मसाक्षी ईश्वरः, तस्य साक्षिरूपेण विद्यमानः अग्निः। पञ्चममस्ति आवसथ्यम्। आवसथ्यं नाम, आवसथ्यम् इत्युक्ते यस्मिन् गृहे यस्मिन् स्थाने आवासः क्रियते इत्युक्ते गृहं, गृहस्य मङ्गलदायकः अग्निः इति एतस्य पञ्चविधस्य अग्नेः नाम। एवं पञ्चविध अग्नयः सन्ति। गार्हपत्यम्, आहवनीयं, दक्षिणाग्निः, सभ्यम्, आवसथ्यम् इति अस्मिन् श्लोके स वदति। एवं ये ब्रह्मविदः सन्ति, पंचाग्नयः सन्ति, ये च तृणाचिकेताः सन्ति, ते जीवब्रह्मणोः विषये ज्ञातुं शक्नुवन्ति इति तत्र वर्णनं करोति। वस्तुतः पूर्वकाले सर्वेषु गृहेषु एतेषाम् अग्नीनां संरक्षणं क्रियते स्म। तदेव छान्दोग्योपनिषदि अपि एतस्य वर्णनं कृतमस्ति, कथं गुरुः स्वगृहे एतेषाम् अग्नीनां संरक्षणं करोति इति सः एतस्य वर्णनं कृतवान्। अत्र पञ्चाग्निविषये ह्यः प्रश्नः पृष्टः आसीत् इति कारणेन एतत् आसीत्। एषः प्रथमः वरः। तदै वरमपि यमः दत्तवान्। यथा पुरस्तात् भविता प्रतीतः औद्दालकिः आरुणिः मत्प्रसृष्टः सुखं रात्रिः शयिता वीतमन्युः त्वं ददृशिवान् मृत्युमुखात् प्रमुक्तम् इति सः अपि तद्
अङ्गीकृतवान्, भवतः पिता भवन्तं स्वागतीकरिष्यति इत्यपि उक्तवान्। अग्रिम प्रश्नः एषः एव, स्वर्गे लोके न भयं किञ्च नास्ति, न तत्र त्वं जरया बिभेति, उभे तीर्त्वा अशनाया पिपासे, शोकातिगो मोदते स्वर्गलोके। अग्रिम प्रश्नः स्वर्ग संबंधी प्रश्नः। स्वर्गलोकः इति यः लोकः अस्ति तत्र किञ्चिदपि भयं नास्ति। हे यम, तत्र भवान् न भवति, न जरया बिभेति, वार्धकम् इति किञ्चिदपि तत्र न भवति। वयः अभवत् खलु, दन्ताः पतिताः, एवं सर्वं तत्र कष्टमेव न भवति। अशना पिपासा, बुभुक्षा पिपासा इति एतद्वयम् इति यदस्ति तदपि तत्र न भवति। अतः शोकादिको मोदते स्वर्गलोके। अतः मनुष्यः तत्र प्राप्य शोकम् अतीत्य मोदते, सन्तोषम् अनुभवति। तं स्वर्गं प्राप्तुम् एकं पवर् अस्ति, अग्निविद्या इति नाम। ताम् अग्निविद्यां मां भवान् बोधयतु, तद् रहस्यं बोधयतु। बहवः योगमार्गे कुण्डलिनी इत्यादि उपनिषदाम् आधारं कृत्वा वदन्ति, प्रथमम् एकं लौकिकं क्षेमम्, अनन्तरं तु उपासना मण्डले विद्यमानः विषयः। वैदिकसम्प्रदाये अग्निकार्यविषये पृच्छति। अरविन्द महर्षिः एतां विद्यां योगशास्त्रपरतया चिन्तनं कृत्वा विचारितवान्, एषः अग्निः कः, नाचिकेताग्निः कः। यथा ह्यः एव एतद्विषये चिन्तितं, बाह्यानि यानि कार्याणि वयं कुर्मः तस्य सर्वस्य आन्तरिकजीवने बहु सम्बन्धः अस्ति। एतद् अस्माकं ऋषयः ज्ञातवन्तः। अतः सर्वस्य एकं करस्पाण्डिङ्ग् एलिमेण्ट् अस्माकम् अन्तः अस्ति। सूर्यस्य एलिमेण्ट् अस्ति बुद्धिः, चन्द्रस्य मनः, पञ्चभूतानि इन्द्रियाणां स्थाने शब्द रूप रस गन्ध स्पर्श रूपेण तत्र तिष्ठन्ति। एवमेव बहिः विद्यमानः अग्निः अपि अन्तः चिदग्निकुण्ड सम्भूतायै नमः इति यथा वदति, चिदग्निरूपेण तत्र तिष्ठति। चितः अन्तः विद्यमानः सः अग्निः, चिदग्निः। अतः चैतन्यम् आन्तरिकः इति एकः महान् बाह्यः लोकः व्यापकतया विद्यमानः अस्ति। एतस्य विस्तृततया विचारः कृतः अस्ति ऋग्वेदे अग्निसूक्ते। अग्निमीळे पुरोहितं यज्ञस्य देवमृत्विजं होतारं रत्नधातमं। तत्रैव वस्तुतया अद्वैतम् आगतम्। अग्निम् ईळे इत्युक्ते, ईडे इत्युक्ते स्तुतिं करोमि इति अर्थः। सः यज्ञस्य पुरोहितः, ऋत्विगपि स एव, होता अपि सः, फलदाता सः एव। अतः अग्नेः विषये बहुत्र स्तुतिः कृता अस्ति। अत्र वयं द्रष्टुं शक्नुमः, ब्रह्मा सः, फलदाता अपि सः एव। अग्निः पूर्वेभिः ऋषिभिः ईड्यः नूतनैरुत। पूर्वकाल ऋषयः यथा अग्नेः नमस्कारं कुर्वन्ति तथा अर्वाचीनकालस्य ऋषीणामपि सः नमस्कारयोग्यः इति एषः अग्निः। स देवानेह वक्ष्यति। सः अग्निः सर्वदेवानाम् आह्वानं करोति, आगच्छतु। अग्निर्होता कविः क्रतुः, स एव होता, स एव मन्त्रद्रष्टा ऋषिः, स एव देवता। क्रतुः अपि अग्निः। सत्यश्चित्रश्रवस्तमः, एवं बहवः मन्त्राः भवन्ति। वस्तुतः एतैः मन्त्रैः सह भक्तिः अपि भवति। तत्र वदति, सनः पितेव सूनवे अग्ने सूपायनो भव। हे अग्नि भगवन्, यथा कश्चन पुत्रः स्वपितुः अङ्कम् आरुह्य उपविशति तथा अहं भवतः सामीप्यं करोमि। यथा पिता स्वपुत्रं पालयति तथा भवान् मां पालयतु इति प्रार्थनां करोति। प्रथमे मन्त्रे एव ऋग्वेदे एषः विषयः आगच्छति। तत्र वस्तुतः समाधिस्थितेः विषयेपि वदति, अग्निना रयिमश्नवत् पोषमेव दिवेति।
येषां कः सः अज्ञान व्यूहान् सर्वान् अपि एषः चिदग्निः दहति एवं तज्ज्ञानं पुष्टिं प्राप्नुवत् वर्धते अन्तः विद्यमानम् अज्ञानं यदा छिन्नं भवति तदा ज्ञानं स्पष्टतां प्राप्नुवत् वर्धमानं भवति। हे अग्निभगवन् भवान् मह्यं ताम् अनुभूति स्फूर्तिं ददातु इति ज्येष्ठाः तस्य व्याख्यानं कृतवन्तः। अतः एषः नचिकेताग्निः तद्विषये पृच्छति। सत्वमग्निम् अग्रिमश्लोके 13 श्लोके स्वर्गमध्येषि मृत्यो प्रब्रूहि त्वं श्रद्दधानाय मह्यं स्वर्गलोका अमृतत्वं भजन्ते एतद्द्वितीयेन वृणे वरेण। तादृशः त्वं स्वर्गमध्येषि स्वर्ग्यम् अग्निं भवान् जानाति। हे मृत्यो प्रब्रूहि वदतु श्रद्दधानाय मह्यम् अहं श्रद्दधानः अस्मि अतः मां भवान् बोधयतु। स्वर्गलोकाः अमृतत्वं भजन्ते अतः एतद् विषये अहं ज्ञातुम् इच्छामि। अतः तत्र अंशद्वयमस्ति अग्निविद्या स्वर्गप्राप्तिमार्गः इति वर्णयति। वस्तुतया एतत् स्वर्गमण्डलम् इति विषये बहुविध चर्चाः सन्ति। स्वर्गः इत्युक्ते स्वर्गः इति एकः लोकः अस्ति वा परलोकः अस्ति वा? केचन वदन्ति अत्रैव सर्वम् अस्ति। अत्र लोकः इत्येव नास्ति। भवान् यस्मिन् मण्डले अस्ति तदनुगुणं भवतः पुरतः कश्चन लोकः आविर्भवति। अस्मिन् लोके इत्युक्ते अत्र एकः लोकः अस्ति तस्मिन् लोके स्वर्गः नरकः इति वादः मूर्खतायै एव। यतः आदिशङ्कराचार्यः दक्षिणामूर्तिस्तोत्रे वदति दर्पणदृश्यमाननगरी तुल्यम् इति। अन्तः विद्यमान वासनानुगुणं बहिः लोकः दृश्यते। स्वर्गः इति मण्डलम् आविर्भवेत् इत्युक्ते तद् मण्डलं तत्र आगच्छति। सर्वाणि अपि मण्डलानि अस्माकं ऋषयः दृष्ट्वा एव लिखितवन्तः। आवश्यकं चेत् सर्व प्लेन् आफ् एक्सिस्टेन्स् अपि तेषां पुरतः आविर्भवेत्। तादृशः कश्चन पुण्यविपाकः अस्ति वा इत्युक्ते तादृश प्लेन् मध्ये एव अनुभोक्तुं शक्यते। अत्र न। इदानीं कापि एका कर्म परिपाकदशा स्वर्गः इति वदामः। इदानीं पश्यतु सर्वत्र गत्वा सर्वेषु गृहेषु पश्यति चेत् पुत्रः कुत्र अस्ति? यूएस् मध्ये अस्ति इति वदति। एषापि एकरीत्या काचित् कर्म परिपाकदशा एव। एतावत् कालं नास्ति इति एकं ग्लोबल् डेस्टिनी अत्र आगतमस्ति। सर्वे तत्र गच्छन्ति। तत्र गत्वा किमपि करणीयम् अस्ति किमपि प्रचलति। तादृशं कर्मणः परिपाकानुसारम् अन्य प्लेन् मध्ये तत् आगच्छति। अतः अग्निः किं करोति इत्युक्ते अग्निः तस्य वाहनमस्ति। अग्निः मां प्रति नयति। अतः भवान् एताम् अग्निविद्यां मां बोधयतु इति। तत् श्रुत्वा सः वदति प्रते ब्रवीमि तदु मे निबोध स्वर्ग्यमग्निं नचिकेतः प्रजानन् अनन्तलोकाप्तिम् प्रते ब्रवीमि अग्निं स्वर्गं प्रापकम् अग्निं हे नचिकेतः प्रजानन् अग्रे गच्छतु प्रकाश अनन्तलोकाप्तिम् अथो प्रतिष्ठां विद्धि त्वम् एतं निहितं गुहायां त्वया यत् प्रार्थितं स्वर्गाय हितं त्वं निबोध। अहं वक्ष्यामि एषा अग्निविद्या स्वर्गलोक फलप्राप्ति साधनम् अस्ति। तथा हि विराट रूपेण जगतः आश्रयं गुहायां निहितं विद्धि। अतः एतत् निहितं गुहायाम् इति। गुहा इत्युक्ते हृदयकुहरं हृदयगुहा इत्येव उच्यते। तद् भवान् जानातु। अहं भवन्तं एताम् अग्निविद्यां बोधयामि इति यमः तं वदति इति एषः श्लोकः। अग्रिमश्लोके अग्निविद्यायाः स्वरूपं सः वर्णयति। तदेव अग्रिमश्लोके वयं पश्यामः। लोकादिमग्निं तमुवाच तस्मै या इष्टका यावतीर्वा यथा वा स चापि तत् प्रत्यवदत् यथोक्तम् अथास्य अग्रे गच्छतु। मृत्युः पुनरेवाह तुष्टः।
अग्निविद्यायाः स्वरूपं कीदृशमस्ति इत्युक्ते लोकादिम्। एषः अग्निः सर्वस्य लोकस्य आदिः। लोकानाम् आद्यम् अग्निं वर्णितवान् यमः। तम् उवाच, तस्मै नचिकेतसे उवाच, कीदृश्यः इष्टिकाः चेतव्याः स्वरूपेण संख्यया यावत्यः येन प्रकारेण च अग्निचयनम् इत्येतत् सर्वम् उक्तवान्। तस्य स्वरूपं समग्रमपि उक्तवान्। स चापि तत् प्रत्यवदत्। सः नचिकेतः मृत्युना प्रोक्तं यथावत् प्रत्युच्चारितवान्। तेन तुष्टः यमः अतीव सन्तुष्टः अभवत्। एतावत् सम्यक् भवान् प्रत्युच्चारितवान् इति सः तम् अग्रे वदति। तम् अब्रवीत्, प्रीयमाणो महात्मा वरं तवेहाद्य ददामि भूयः। तवैव नाम्ना भवितायमग्निः शृङ्कां चेमाम् अनेकरूपां गृहाण इति तत्र सः वदति। प्रीयमाणः अतीव सन्तुष्टः, प्रीत्या अक्षुद्रबुद्धिः यमः पुनरपि वरमेकं दास्यामि इति, वरत्रय अपेक्षया पुनरेकम् अपि दद्याम् इति सः वदति। अयम् अग्निः तव नाम्ना च भविता। एतः परम् एतस्य अग्नेः नाम नचिकेताग्निः इति भविष्यति। एकां शब्दवतीं रत्नमयीं मालां गृहाण इत्यभ्युक्तवान्। अहम् एकां मालां भवते ददामि, तां मालामपि भवान् स्वीकरोतु। शृङ्का इत्यस्य अकुत्सिता कर्ममयी गतिः इत्यपि अर्थः शाङ्करभाष्ये विवक्षितः। शृङ्गा इत्युक्ते पुनः तया मालया कर्मलोके तं बालकं बद्धुं प्रयत्नं कृतवान् इत्यपि अर्थः तत्र वर्णितः। इमाम् अनेकरूपां शृङ्कां गृहाण इति सः यमः तं वदति। तदेव अस्मिन् श्लोके उक्तम्। एतस्य कर्मणः स्तुतिम् अग्रे करोति। तृणाचिकेतः त्रिभिरेत्य सन्धिं त्रिकर्मकृत् तरति जन्म मृत्यु ब्रह्मजज्ञं देवमीड्यं विदित् निचाय्य इमां शान्तिम् अत्यन्तम् एति। एतत् कीदृशमस्ति इत्युक्ते तृणाचिकेतः त्रिवारम् अग्निः येन चितः सः तृणाचिकेतः। यः त्रिवारम् एतस्य नचिकेत अग्नेः उपासनां करोति सः तृणाचिकेतः। त्रिभिरेत्य सन्धिं, त्रिभिः एत्य सन्धिं, मातृ पितृ आचार्यैः संधानम् अनुशासनं यथावत् प्राप्य शिरोधार्य। मनुष्य जीवने पिता माता गुरुः एतेषां त्रयाणां मार्गे एव गन्तव्यं। मातुः आलिङ्गनं, पितुः लौकिकजीवने मार्गदर्शनम्, आध्यात्मिकजीवने गुरोः मार्गदर्शनम्। एतत् त्रयमपि यस्मै समये न लभ्यते तस्य जीवनमपि कष्टाय भवति। अतः एकं न्यूनं चेदपि तत्र न्यूनता भवति। अतः एतेषां त्रयाणामपि आशीर्वादः अपेक्षितः इति यमः वर्णयति। त्रयाणाम् आशीर्वादेनैव कश्चन जीवने पूर्णतां प्राप्नोति। तेन एकः जीवने ईश्वर साक्षात्कारं करोति। ईश्वरः अस्ति, सः एव मम जीवन लक्ष्यम् इति सः जानाति। त्रिकर्मकृत् तत्र अग्रिमं वदति। इज्या अध्ययन दानानां कर्ता। इज्या नाम यागः, अध्ययनं नाम स्वाध्यायः, दानम्। एतत् त्रयमपि प्रत्येकं जनेन करणीयम् इति भगवद्गीतायामपि उक्तमस्ति। यज्ञः दानं तपश्चैव पावनानि मनीषिणाम् इति अस्ति। अथवा तपस्वाध्याय प्रणिधानानि क्रियायोगः इति पतञ्जलेः योगसूत्रेपि एतस्य वर्णनं कृतम्। अतः कर्मकृत् इत्युक्ते त्रिविधम् एतादृशं कर्म। एकं तु तपः, स्वस्य न्यूनताः न्यूनीकृत्य स्वजीवनम् अन्येषाम् उपयोगाय यापनं तपः। सद्ग्रन्थानाम् अध्ययनं, सद्विचाराणाम् अनुसन्धानं, मन्त्रजपः, स्वाध्यायः, एतत् सर्वं स्वाध्याये अन्तर्भवति, अध्ययने अन्तर्भवति। दानम् ईश्वरप्रणिधानम् इत्युक्ते ईश्वरस्य शरणं गत्वा तस्य आराधनम् इति। एवं त्रिभिः सह सम्बन्धं कृत्वा अभ्यासत्रयं यः करोति। एवम् अत्र त्रि इति विषयत्रयम् उक्तमस्ति। त्रिणाचिकेतः त्रिभिरेत्य सन्धिं त्रिकर्मकृत्
एवं यः कार्यत्रयं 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 करोति सः जन्म मृत्यु तरति इति उक्त्वा तथा च ब्रह्मणः हिरण्यगर्भात् जातः ब्रह्मजः ब्रह्मजश्चासौ ज्ञश्च वस्तुतया आत्मस्वरूपस्य एकमात्र वन वर्ड किमित्युक्ते ज्ञः जानाति इति ज्ञः ब्रह्मजज्ञः तादृशं गुणवन्तं स्तुत्यं देवं शास्त्रतो विदित्वा यः एवं प्राप्नोति सः शान्तिम् उपरतिम् अत्यन्तं प्राप्नोति वैराज्यं पदं प्राप्नोति विराट स्वरूपम् इति यद् पूर्वं वर्णितं तादृशं स्वरूपं एषः प्राप्नोति अतः त्रिनाचिकेतस्त्रिभिरेत्य सन्धिं त्रिकर्मकृत् तरति ब्रह्मजज्ञं देवमीड्यं विदित्वा निचाय्य इमां शान्तिम् अत्यन्तं येति इति उक्त्वा अग्निविद्या चयनं यद् यदस्ति तस्य फलस्य उपसंहारं करोति यमः त्रिनाचिकेतः त्रयमेतद् विदित्वा य एवं विद्वान् चिनुते नाचिकेतं स मृत्युपाशान् पुरतः प्रणोद्य शोकातिगो मोदते स्वर्गलोके त्रिनाचिकेतः यः त्रिवारं नाचिकेत यागं कृतवान् तादृशः त्रयमेतत् विदित्वा पूर्वोक्तम् एतत् कार्यत्रयमपि ज्ञात्वा त्रिभिरेत्य सन्धिं त्रिकर्मकृत् त्रिनाचिकेत एतत् त्रयमपि ज्ञात्वा सः एव विद्वान् चिनुते नाचिकेतं नाचिकेत यागमपि यः करोति तादृशः किं करोति इत्युक्ते सः विद्वान् आत्मरूपेण अग्निचयनं करोति यः निर्वर्तयति अधर्म अज्ञान रागद्वेषादि लक्षणान् मृत्युपाशान् मृत्योः एते एव पाशाः किं किम् अधर्मः अज्ञानं रागः द्वेषः इत्यादि मृत्युपाशान् पुरतः प्रणोद्य शरीरपातात् पूर्वमेव शरीरं तु पतत्येव तस्मात् पूर्वमेव प्रणोद्य निवार्य शोकातिगो मोदते स्वर्गलोके मानस दुःखैः वर्जितः स्वर्गलोके आनन्दं सन्तोषम् अत्यन्तम् अनुभवति इति सः एतस्य नचिकेत अग्नि तस्य विषये बहु प्राधान्येन अत्र अग्निविद्यायाः स्वरूपं तत् कथं करणीयम् इति क्रमं तथा च तत् करणेन कः लाभः तेन किं सः प्राप्नोति इति यमः विस्तरेण नचिकेतसम् अग्निविद्यायाः विषये बोधयति एष ते अग्निर्नचिकेतस्वर्ग्यो यमवृणीथा द्वितीयेन वरेण एतमग्निं तवैव प्रवक्ष्यन्ति जनासः तृतीयं वरं नचिकेतो वृणीष्व हे नचिकेतः द्वितीयेन वरेण यम् अवृणीथाः भवान् यद् पृष्टवान् स्वर्ग्यम् एषः अग्निः कीदृशः स्वर्ग्यः स्वर्गप्रदाने योग्यः तादृशम् अग्निं भवते मया बोधितम् अग्निं भवान् जानातु तादृशम् अग्निं जनासः अत्र सामान्यतः सः छान्दसः प्रयोगः जनासः इत्युक्ते अस्माभिः जनाः इति स्वीकरणीयः जनासः प्रवक्ष्यन्ति किम् इति भवतः नाम्ना एव तवैव प्रवक्ष्यन्ति इतः परम् एतस्य नाम नचिकेतं वारं वारं वदति यमस्य तादृश आनन्दः तृतीयं वरं वृणीष्व इतः परं भवान् तृतीयं वरं पृच्छतु हे नचिकेतः स्वर्गसाधनः यः अग्निः त्वया प्रार्थितः द्वितीयेन वरेण सः वरः दत्तः मया तथा च तमग्निं जनाः तव नाम्ना प्रवक्ष्यन्ति इति मम चतुर्थो वरस्तुभ्यं buy 3 get 1 free इव अन्यदेकमपि ददामि इति सः उक्तवान् इदानीं त्वं तृतीयं वरं वृणीष्व यस्मिन् अदत्ते अहं ऋणवान् भविष्यामि अतः कृपया भवान् तृतीयं वरम् इतः परं पृच्छतु इति सः वदति वस्तुतया एतादृश
अग्निकार्याणि यानि वर्णितानि इदानीम् एतानि कुत्र सन्ति इति अस्माकं मनसि सन्देहः भवति। ईशावास्योपनिषदि वदति कर्मकाण्डे एतानि सर्वाणि रहस्यानि बहूनि नष्टानि अभवन्। शरीरमण्डले ऋषयः सम्यक् जानन्ति यत् पर्फेक्ट्लि सुखेन भवितुं न शक्यते, तथापि मैक्सिमम प्रॉब्लम अवॉइड कृत्वा एवमेव कर्ममण्डले गमनाय एकं राजमार्गं ऋषयः सेट् कृतवन्तः। किन्तु अस्माकं दौर्भाग्यं वयम् एतत् सर्वं तपसः अभावात् इन्द्रियलौल्यता कारणेन वयं त्यक्तवन्तः। बलस्य अभाव कारणेन 19th सेञ्चुरी मध्ये बुद्धिः अपि विकृता जाता इत्यतः उपेक्षितवन्तः वयम्। इदानीं केवलं किम् अस्ति इत्युक्ते बाह्यम् औटर् शेल् एव अस्ति, अन्तः विद्यमानं किमपि एसेन्स् नास्ति। ते अस्मिन् लौकिकजीवने कथम् अध्यात्मस्य नाशः न करणीयः इति ते जानन्ति सम्यक्। तत्रैव अस्य अग्नेः संरक्षणं करणीयं, कथं करणीयम् एतत् सर्वम् अपि वस्तुतया पश्यामः चेत् पृथिव्याः सम्बन्धः आवश्यकः, जलेन सह सम्बन्धः आवश्यकः किल, आकाशेन सह सम्बन्धः आवश्यकः, वायुना सह सम्बन्धः आवश्यकः, तत्रैव अग्नेः सम्बन्धः, सूर्येण सह सम्बन्धः, चन्द्रेण सह सम्बन्धः, प्रकृतौ विद्यमानानां सर्वेषां जालानां जीवजालानां सम्बन्धः रक्षणीयः, तस्य आराधनं करणीयं। देवता देवता इति ते रक्षितवन्तः। वयं सर्वाः देवताः किं कृतवन्तः, मन्दिरेषु स्थापयित्वा त्यक्तवन्तः, ईश्वरं सर्वत्र द्रष्टुं त्यक्तवन्तः। वयम् एकरीत्या सेमिटिक् रिलिजियन्स् अभवाम। एक्चुअली मन्दिरम् इति सङ्कल्पः बौद्धविहारैः सह एव आगतः, अनन्तरं वयमपि तत् स्वीकृत्य अब्सर्व् कृतवन्तः तावदेव। अतः वस्तुतया वृक्षः देवः, पर्वतः देवः, गंगा देवी, तत्तीरे गंगा मंदिरम् इति निर्माय पूजां कृत्वा गंगायाः नाशं कर्तुम् आरब्धवन्तः, उपेक्षितवन्तः, नाशितवन्तः। एतदेव मन्दिरम्, एषा एव देवता। एकं सस्यम्, एकः वृक्षः, प्रतिमन्दिरं स्थलवृक्षः भवति। एतत् सर्वमेव अस्माभिः संरक्षणीयं, परस्परं भावयन्तः श्रेयः परम् अवाप्स्यथ इति एतं सङ्कल्पम् उपनिषद्द्वारा अस्माकं ऋषयः अस्माकं पुरतः, नो चेत् एतत् किम् अग्निविद्या इति अस्माकं कदाचित् संशयः भवति। एतत् सर्वम् अस्माकं जीवनेन सह सम्बद्धं वा इति अस्माकं सन्देहः न भवतु इत्यतः एव अग्निम् अस्माकं पुरतः स्थापितवन्तः इति उक्त्वा यमः इदानीं तृतीयवरं पृच्छतु इति तं वदति। तृतीयं वरं यदा सः पृष्टवान् नचिकेतः, तदा यमः चकितः, आश्चर्यचकितः जातः। एतादृशम् एकं सः कथं वरं पृच्छेत्? यमं दृष्ट्वा सः साक्षात् पृच्छति, भवतः स्वरूपं किं, भवान् कः इति साक्षात् पृच्छति। मरणस्य सम्मुखीकरणं विना मरणात् बहिरागमनं न साध्यम्। एतस्य निरूपक कथा एव नचिकेतसः कथा। यमस्य समीपं भवतः स्वरूपं किं, समान संप्रदायः एव भागवतेपि अस्ति। परीक्षित महाराजः साक्षात् मरणमेव सम्मुखीकरोति। एवमेव भागवतस्य प्रारम्भः अस्ति। किमर्थं मङ्गलरूपेण भागवतस्य प्रारम्भः नास्ति? एवं भागवतस्य प्रारम्भं किमर्थं कुर्वन्ति इत्यपि कदाचित् जीवने भवति। अतः मृत्युसम्मुखीकरणं विना अन्यत् किमपि साध्यं नास्ति। मृत्युः पुरतः अस्ति। तस्मिन् औपनिषदे वैदिके सम्प्रदाये एव एतत् सर्वमपि अन्तर्भवति। रामायणे रामः वदति, सहैव मृत्युर्व्रजति सह मृत्युर्निशीदते गत्वा सुदीर्घम् अध्वानं सह मृत्युर्निवर्तते। भवान् चलति चेत् भवता सह मृत्युः चलति, भवान् उपविशति चेत् भवता सह मृत्युरुपविशति। अतः मृत्युः सर्वदा छाया इव भवता सह भवति। मृत्युं पश्यति। मृत्योः दर्शनं विना मरणरहित स्थितिः न भवति। मरणभययुक्ताः मुमुक्षवः जिज्ञासवः अथवा मरणस्य विचारसमये बुद्धस्यापि मरणमेव खलु पुरतः आसीत्। सिद्धार्थराजकुमारः अपि प्रथमं मरणं दृष्टवान्। गमनमार्गे एकं शवशरीरं पश्यति। तस्य पिता मरणम् इत्येकं शब्दमेव तं न बोधितवान्। एतत् किम्? एतदेव मरणं, व्याधिः। एकं हिस्टारिकल रेकॉर्ड किम् इत्युक्ते एकस्य रोगः एव न आसीत्। यतः जननानन्तरं सः मरणं प्राप्तवान्। जननानन्तरं गतः चेदेव रोगः न भवति, कष्टमपि न भवति। मरणम् इति विषये
कालिदासः वदति मरणं प्रकृति शरीरिणां विकृतिर्जीवितमुच्यते बुधैः। मरणं जनानां स्वभावः, जीवितमेव विकृतिः। एतत् कालिदासस्य एक दर्शनं। वस्तुतः तार्किकाः वदन्ति एकः घटः अस्ति इत्युक्ते घटस्य भावः अस्ति, वयं जानीमः। तत् घटं चेत् घटस्य अभावः अस्ति। इतोपि वदन्ति घटस्य सत्तायामेव घटस्य अभावोऽपि अस्ति। घटः तत्र अस्ति इति कारणेन घटस्य अभावं वयं ज्ञातुं न शक्नुमः। किन्तु तर्कः किं सूचयति इत्युक्ते शरीरात् पूर्वमपि मरणमस्ति, शरीरात् पूर्वमपि तत्र मरणमस्ति, शरीरस्य मरणात् परमपि तत्र मरणम् इत्येकम् अस्ति एव। विचारकुशलाः किं वदन्ति इत्युक्ते एककाले न आसीत् इति वस्तु एककाले न भविष्यति इति वस्तु, तस्य नाम प्रागभावः, प्रध्वंसाभावः। एतयोः मध्ये जायते इति एकः सम्भवः एव नास्ति। विचारम् एवं कुर्मः चेत् अस्माकं ज्ञानं भवति। आदौ अन्ते च यन्नास्ति वर्तमानेऽपि तत् तथा। केवलं सिनेमा स्क्रीन् मध्ये सिनेमा इव आरम्भेऽपि अस्ति, अन्तेऽपि अस्ति, मध्येऽपि किमपि दृश्यते। माया इत्युक्ते मृत्युः। तं मृत्युं सम्मुखीकरणं विना वयम् अवरोद्धुं न शक्नुमः। अतः मृत्योः सम्मुखीकरणं करणीयमेव। एषा उपनिषत् तदेव बोधयति। मृत्युजयं मृत्युञ्जयं मृत्युभियाश्रितानाम् अहं मतिर्मृत्युमुपैति पूर्वम् अधस्वभावात् अमृतेषु तेषु कथं पुनर्मृत्युधियोऽवकाशः। मृत्युभयं यदा अस्माकम् अन्तः भवति तदा ईश्वरः अनुग्रहं करोति। इदानीं मन्दिरं गच्छति चेदपि सामान्यतया मन्दिरेषु दक्षिणभारते मन्दिरं गच्छति चेत्, शिवमन्दिरं गच्छति चेत् भस्म ददाति। तस्य अर्थः कः? एतदेव सत्यं, भवान् मृत्युं द्रक्ष्यति। तद् वदति चेत् कोऽपि पुनः मन्दिरं न गच्छति, किन्तु सूचनया भस्म ददाति। द टेस्ट ऑफ डेथ तद् दर्शयति। भागवते विनोदेन कश्चन प्रसङ्गः। शुक्राचार्यः मारितान् असुरान् सर्वान् अपि कामपि एकां विद्यां पाठयित्वा उज्जीवितवान्। महाबलिना सह युद्धं कुर्वतः इन्द्रस्य विस्मयः अभवत्। एतत् कथं? ह्यः एव अयम् असुरः मया मारितः, एषः इदानीम् उत्थाय आगच्छन् अस्ति खलु, एनर्जेटिकली आगतः खलु इत्युक्ते असुराः उक्तवन्तः, हे इन्द्र, मरणं कियत् सुखकरम् इति भवान् जानाति वा? एकवारं मरणं प्राप्य पश्यतु। रात्रौ निद्रां कृत्वा प्रातः उत्तिष्ठति चेदेव कियत् एनर्जेटिक् अनुभवति। मरणं कृत्वा द्रष्टव्यं कियत् सुखमस्ति, तावत् एनर्जेटिक् तदस्ति। अतः जीवन्नेव यदि कश्चन तस्य निश्चलतत्त्वस्य अनुसन्धानं करोति तर्हि प्रकृतेः कमपि सम्पर्कं विना, शरीरसम्पर्कं विना महापुरुषान् पश्यति चेत् ज्ञाननिष्ठानां तेषां कदाचित् साधना निर्दिष्टा कदापि न भवति। पूर्णस्थितौ पूजा अनुष्ठानम् अन्यं कमपि व्यवहारं करोति वा इति संशयः भवति। किन्तु तत्र गत्वा पश्यति चेदपि सर्वदा पूर्णस्थितिः तेषु तत्र भवति। अतः कस्यामपि स्थितौ तां पूर्णस्थितिं सः न त्यक्ष्यति। स्वस्थितिः, निश्चलतत्त्वम् इत्यादि शब्दान् वदति। सा क्रियाकारकादि त्रुटिः तत्र न भवति। एतत् करणीयं, तत् करणीयम्, एवं भवितव्यं, तथा भवितव्यम्। एतत् सर्वं कदा आगच्छति? अहम् इति यदा अन्तःकरणवृत्तिः इति वदन्ति वेदान्तशास्त्रे। अन्तःकरणवृत्तिः यदा उत्थापिता भवति तदा एतत् सर्वम् आगच्छति। किन्तु सा स्वरूपस्थितिः प्रकृतेः दोषं सर्वं निष्कासयति। मरणं यथा शरीरं निष्कासयति तथा शरीरे एव भूत्वा वयम् अपि रिलीस्ड् भवामः। एतस्य ज्ञानस्य तात्पर्यं तदेव। मरणेन एतत् प्राप्तुं न शक्यते। योगवासिष्ठे एका कथा एवमेव आगच्छति। कश्चन महाराजः सर्वं परित्यज्य गतः। एतत् सर्वं मास्तु इति कुत्रचित् आश्रमं गतवान्। तस्य पत्नी ज्ञातवती एषः कुत्र अस्ति इति ज्ञातवती। अन्विष्य यदा आगतवती तदा सा तं वदति,
भवता इतोपि बहु त्यक्तव्यम् अस्ति। अहं तु त्यक्तवान् एव खलु, राज्यं त्यक्तवान्, सम्पदः त्यक्तवान् इति वदति। तदा सा वदति तत् न, इतोपि त्यक्तव्यमस्ति। तर्हि तत्र विद्यमानानि पात्राणि वस्तूनि सर्वाणि अपि त्यजेत्। न न, इतोपि भवता त्यक्तव्यमस्ति इति सा वदति। तदा सः पर्वतमारुह्य स्वशरीरं त्यक्तुं गच्छति। तदा सा वदति भवान् शरीरं त्यजति चेत् पुनः जन्म न प्राप्नोति वा? भवतः अन्तः इतोपि सूक्ष्म शरीरमस्ति, कारण शरीरमस्ति, एतत् सर्वं भवतः अग्रिमजन्म प्रति ट्रान्स्फर् भवति एव। एवं सर्वं भवान् शरीरत्यागेन ज्ञानं प्राप्तुं न शक्नोति। भवता इतोपि अन्तः विद्यमानं किञ्चित् त्यक्तव्यं। तत् किम् इति ज्ञात्वा अहङ्कारः इति सः अनन्तरम् अवगच्छति इति योगवासिष्ठे काचित् घटना। एवं केवलं शरीरत्यागेन एतत् न गच्छति, जीवन्नेव कश्चित् ज्ञानं प्राप्नुयात्। अभिमानं विना वर्तनमेव सा स्थितिः, शरीरसम्पर्करहित स्थितिः। अतः मरणं पृष्टवान् नचिकेताः। किमर्थं मरणं पृष्टवान् इत्युक्ते तत् रहस्यं सः ज्ञातुं मरणस्य स्वरूपविषये नचिकेतसः एषः प्रश्नः। येयं प्रेते विचिकित्सा मनुष्ये अस्तीत्येके नायमस्तीति चैके एतद्विद्याम् अनुशिष्टः त्वयाहं वराणाम् एष वरः तृतीयः। तृतीयः वरः कः इत्युक्ते येयं प्रेते, मनुष्यः यदा मरणं प्राप्नोति काचित् विचिकित्सा भवति, सन्देहः इति अर्थः। का विचिकित्सा? संशयः कः? मरणानन्तरं मनुष्यः अस्ति इति केचन वदन्ति, नास्ति इति अन्ये केचन वदन्ति। शरीरमृत्योः अनन्तरं किं भवति, किं सम्भवति इति मम सन्देहः अस्ति। अहम् एतत् विद्याम्, एतदहं ज्ञातुम् इच्छामि। त्वया अनुशिष्टः, त्वया बोधितः, यमेन त्वया बोधितः अहम् एतत् ज्ञातुम् इच्छामि। वराणाम् एषः वरः तृतीयः। तस्य उत्तरम् अन्यत्र श्रुति वदति, किन्तु वस्तुतः अस्मिन् प्रश्ने ब्रह्मविद्या गुम्भिता अस्ति इत्यतः यमधर्मः मन्दं तं प्रश्नं स्लिप् कर्तुम् इच्छति। यतः the moment you start looking at the death, it will disappear like a snake in a rope. अतः मरणविषये पृच्छति चेत् गृहेपि किं वदन्ति, मरणविषये सर्वं मा वदतु इति वदति। सः कोऽपि दोषपूर्णः विषयः इव चिन्तयन्ति, एतत् सर्वं न वक्तव्यं, मौनं भवतु। जननं मात्रं बहु सन्तोषकरकार्यम् इव, हैप्पी बर्थडे गायन्ति, हैप्पी डेत् डे इति कोऽपि न वदति। कारणं गतः जनः सुखेन गतः, रिलीस् तत्र अभवत्। एषः बालकः कथम् आगच्छति? जननसमये रुदन् आगच्छति, अन्येषामेव आनन्दः, वयमपि एवमेव, वयमिव एषः अपि बद्धः किल इति। अतः सः चिकित्सा, मम विचिकित्सा अस्ति, संशयः अस्ति। यमः वदति एतत् सर्वं मा पृच्छतु, एषः साधारणः प्रश्नः न। यमः बहु संकोचम् अनुभवति एतस्य प्रश्नस्य उत्तरदाने। अतः अग्रे सः वदति, देवैरत्रापि विचिकित्सितं पुरा न हि सुविज्ञेयम् अणुरेष धर्मः अन्यं वरं नचिकेतो वृणीष्व मामोपरोत्सीः इति मासृजैनम्। अग्रे वदति, हे नचिकेतः, देवाः अपि एतद् विषये रहस्यं ज्ञातुम् इच्छन्तः। विचिकित्सितं, देवैरत्रापि विचिकित्सितं, न हि सुविज्ञेयम्, एतद् ज्ञातुं न शक्यम्। अणुरेष धर्मः, एषः धर्मः अतीव अणुः, अणुर्नाम सूक्ष्मः। अतः अन्यं वरं नचिकेतो वृणीष्व, हे नचिकेतः अन्यं वरं वृणीष्व। मामोपरोत्सी, मां मा उपरोत्सीः, उपरोत्सीः इत्युक्ते उपरोधं, पुनः पुनः अनुरोधं मा करोतु, मा सृजैनम्, एतं प्रश्नं मदर्थे त्यजतु। एतस्य कृते उत्तरं दातव्यम् इति एक हठं कृत्वा, निर्बन्धं कृत्वा, एनं वरं मां प्रति त्वं विमुञ्च इति एतस्मात् प्रश्नात् स्लिप् कर्तुम् इच्छति यमः। देवैरत्रापि विचिकित्सितं पुरा न हि सुविज्ञेयम् अणुरेष धर्मः अन्यं वरं नचिकेतो वृणीष्व मामोपरोत्सीरति मा सृजैनम् इति
सः वदति एतत् श्रुत्वा नचिकेतसः उत्तरं देवैरत्रापि विचिकित्सितं किल त्वं च मृत्यो यन्न सुविज्ञेयमात्थ वक्ता चास्य त्वादृङ्नो न लभ्यः नान्यो वरस्तुल्य एतस्य कश्चित् सः त्यक्तुं सिद्धः नास्ति देवैरत्रापि विचिकित्सितं किल अस्मिन् विषये देवाः अपि सन्देहं कुर्वन्ति इति किल मृत्योत्वम् अथ भवान् उक्तवान् एतत् न सुविज्ञेयम् एतस्मिन् विषये देवानामपि सन्देहो अस्ति इति उक्तवान् खलु अतः अपि मया एतदेव ज्ञातव्यमस्ति तर्हि सः एव प्रश्नः मम अस्ति वक्ता च अस्य त्वादृङ्नो न लभ्यः भवादृशः वक्ता कुत्र लभ्यते मम एक उत्तम चान्स् इदानीं लब्धं त्वादृग् अन्यः वक्ता न लभ्यः यमः किं गमनागमनमार्गे लभ्यः कश्चन विषयः वा भवादृशम् एकम् अहं प्राप्य अन्यत् किमपि पृच्छामि चेत् मादृशः मूर्खः अन्यः कः भवति इत्येव तस्य कथनस्य तात्पर्यम् अतः नान्यो वरः तुल्यः एतस्य कश्चित् कश्चिदपि अत्र तुल्यः वरः अन्यः नास्ति इति देवैरत्रापि विचिकित्सितं किल देवानामेव सन्देहश्चेत् अहं कथं त्यजामि भवता एतदेव वक्तव्यं यमः अत्र सम्यक् गृहीतः जातः इतः परं बालकस्य प्रलोभनं कारयति बालकस्य परीक्षणं करोति किं वदति इति पश्यामः शतायुषः पुत्रपौत्रान् वृणीष्व बहून् पशून् हस्ति हिरण्यम् अश्वान् भूमेर्महदायतनं वृणीष्व स्वयं च जीव शरदो यावदिच्छसि स वदति हे बालक 100 वर्षाणि यावत् जीवतां पुत्रपौत्राणां दर्शनं भवान् यथा प्राप्नुयात् तथा अहं करोमि इत्युक्ते भवतः पुत्रपौत्राणामपि शतायुः भवतु तावत् पृच्छतु पशून् पृच्छतु हस्ति गजान् पृच्छतु हिरण्यं रत्नानि पृच्छतु अश्वान् पृच्छतु भूमेर्महदायतनं वृणीष्व भूमेः महद ऐश्वर्यं बृहत् एक बंगला पृच्छतु अहं निर्माय ददामि भवते तादृशम् एकं स्थानम् अहं भवते व्यवस्थापयामि सर्वं पृच्छतु स्वयं च जीव शरदो यावदिच्छसि यावत् भवान् जीवितुम् इच्छसि भवान् जीवितुम् इच्छति तावत् भवान् जीवतु एतत् सर्वम् अहं भवते दातुं सिद्धः अस्मि ब्रह्मविद्यां मा पृच्छतु एतत् तुल्यं यदि मन्यसे वरं वृणीष्व वित्तं चिरजीविकाञ्च महाभूमौ नचिकेतस्त्वमेधि कामानां त्वा कामभाजं करोमि स वदति अस्याः विद्यायाः तुल्यं यदि अन्यं वरं यदि मन्यसे तर्हि धनं चिरजीविकां महाभूमौ नचिकेतस्त्वमेधि अस्मिन् अस्यां महाभूमौ भवन्तं राजानं करोमि कामानां त्वा कामभाजं करोमि सर्वेषां कामानां कामभाक् भवान् यथा भवेत् तथा अहं भवन्तं करोमि कदाचित् जनानां मनसि चिन्तनं भवति एषः बालकः मूर्खः अस्ति वा कीदृश एक चान्स् लभ्यते एक स्वामीजी शिवानंद सरस्वती इति वदति स्म स्वामीजी तपः करोति चेत् अप्सरसः पुरतः नृत्यन्ति इति वदन्ति खलु तद् अस्मिन् कालेपि भवति वा इति पृष्टवान् तदा स्वामीजी आम् इति उक्तवान् तर्हि मयापि तपः करणीयं तपः किमर्थम् इत्युक्ते अप्सरसां प्राप्त्यर्थं तस्मिन् काले अप्सरस् अस्मिन् काले एप्स् एव एप्स् पर्याप्तम् एतदेकं मोबैल् फोन् इति यदस्ति वयं नष्टाः भवामः एतदेकं वस्तु अस्मान् सर्वानपि लक्ष्यात् चावयितुं पर्याप्तं मार्गभ्रमणं कारयति इन्द्रस्य कथायाम् एवमेव अस्ति रामायणे एकः ऋषिः तपः कुर्वन् आसीत् तस्य तपसः भङ्गं कर्तुम् इन्द्रः आगत्य तस्य हस्ते एकां छुरिकां दत्तवान् केवलम् एकां छुरिकां दत्तवान् तया छुरिकया सह व्यवहारम् आरब्धवान् तस्य तपः प्रणष्टम् अतः एक लघु वस्तु अस्माकं तपसः नाशं कर्तुं समर्थं भवति अतः अस्मिन् विषये नचिकेतसः स्पष्टता अतीव अधिका आसीत्
इति उक्त्वा ये ये कामा दुर्लभा मर्त्यलोके सर्वान् कामान् छन्दतः प्रार्थयस्व इमा रामाः सरथाः सतूर्याः न हीदृशा लम्भनीया मनुष्यैः आभिर्मत् प्रत्ताभिः परिचारयस्व नचिकेतो मरणं मा अनुप्राक्षि। हे नचिकेतः मरणं मा पृच्छतु, मरणम् एकं मा अनुप्राक्षीः। ये ये कामाः दुर्लभा मर्त्यलोके, अस्मिन् मनुष्यलोके मर्त्यलोके मरणयुक्तलोके वस्तुतया यमः मध्ये मध्ये सूचनां यच्छन्नेव प्रलोभनं कारयति। गुरोः वैशिष्ट्यं तदेव, भवान् मर्त्यलोकः भवान् मर्त्यः इति वदन्नेव अस्ति, तदापि प्रलोभनमपि कारयति। सर्वान् कामान् छन्दतः प्रार्थय, यथा इच्छसि तथा स्वीकुरु। इमा रामाः, रामाः नाम रमयन्ति इति रामाः स्त्रियः महिलाः। रामशब्दः अस्ति पुल्लिङ्गे चेत् रामः, दीर्घं कुर्मः चेत् रामा इति भवति। अतः रामशब्द उच्चारणसमये श्रद्धा करणीया, रामः वा रामा वा इति चिन्तनीयं। दीर्घीकृत्य वदति चेत् महिला इति अर्थः भवति। इमा रामाः रमयन्ति इति रामाः, चपलाक्ष्यः इति अर्थः। अतः एकः रामशब्दः मोक्षकारणं, रामा शब्दः पतनकारणम् इति भवति। अतः सरथाः, कार् बस् सर्वमपि ददामि। सतूर्याः, वाद्यसहितं वादित्रसहितं सर्वसहितं ददामि, स्त्रीधनमिव। न हीदृशाः लम्भनीया मनुष्यैः, ईदृशं वस्तु मनुष्यलोके प्राप्तुमेव न शक्यते। अतः आभिर्मत् प्रत्ताभिः, प्रत्ताभिः इत्युक्ते मया दत्ताभिः सर्वाभिः रामाभिः महिलाभिः परिचारयस्व, भवतः परिचरणं कारयतु। ताः भवतः पादप्रक्षालनं कुर्युः, पादमर्दनं कुर्युः, भवतः सेवां कुर्युः, तादृशं भवान् उपयोगं करोतु। नचिकेतो मरणं मानुप्राक्षीः, नचिकेतः मरणं मात्रं मा पृच्छतु। सः बालकः अचलः तिष्ठति। नचिकेतसः प्रत्युत्तरं, शोभावा मर्त्यस्य यदन्तकैतत् सर्वेन्द्रियाणां जरयन्ति तेजः अपि सर्वं जीवितम् अल्पमेव तवैव वाहाः तव नृत्यगीते। प्रकाश, तत्र मध्ये मया प्रेषित कानिचित् भाष्यवाक्यानि अपि आसन्, तानि अपि योजयतु। उत्तमानि कानिचित् भाष्यवचनानि अपि तत्र सन्ति। इदानीं केवलम् अर्थः अत्र अस्ति, तानि वाक्यानि अपि योजयामः चेत्, अत्र अर्थः अस्ति भवतु, तानि अपि मया प्रेषितानि, एकवारं पश्यतु। तदा शोभावाः इत्यस्य विवरणं सः वदति। श्वः भविष्यन्ति वा न भविष्यन्ति वा इति संशययुक्ताः भावाः, श्वः अपि भविष्यन्ति वा न वा इति सन्देहयुक्ताः एव भावाः शोभावाः मर्त्यस्य सन्ति। हे अन्तक इति सः आह्वानं करोति। हे अन्तक इत्युक्ते यः सर्वस्य अन्तं करोति, भवानेव सर्वमपि समापयति, अतः भवान् अन्तकः अस्ति। सर्वेन्द्रियाणां जरयन्ति तेजः, नाम लब्धं वा प्रकाश? सर्व इन्द्रियाणां तेजः अपि जरयन्ति, नाशयन्ति। यदि तेषु भोगेषु वयं रमणं कुर्मः तर्हि अस्माकम् एनर्जी सर्वं तत्र समाप्तं भवति। इदानीन्तन कार्याणि साक्षात् वयम् अन्वयं कृत्वा द्रष्टुं शक्नुमः। केवलम् एतद् उपनिषत् यशः प्रभृतीनां क्षपयितारः, एते सर्वे भावाः किं कुर्वन्ति? भवतः धर्मं, वीर्यं, प्रज्ञां, तेजः, यशः सर्वमपि नाशयन्ति। ब्रह्मणोऽपि जीवितम् आयुः अल्पमेव। किमुत अस्मदादि दीर्घजीविका? अस्मदादीनां दीर्घजीविकायाः किमस्ति? ब्रह्मणः जीवितमपि अल्पमेव अस्ति इति उक्त्वा, अतः सः वदति, न वित्तेन तर्पणीयो मनुष्यो लप्स्यामहे वित्तमद्राक्ष्म चेत्वा जीविष्यामो यावदीशिष्यसि त्वं वरस्तु मे वरणीयः स एव। सः वदति, वित्तेन मनुष्यः न तर्पणीयः। मनुष्यस्य सन्तोषः केवलं धनेन न भवति,
यावत् पर्यन्तं भवान् यमपदे अस्ति तावत् भवतः दर्शनेन मनुष्यः अल्पायुः अल्पधनः वा कथं स्यात्? अहं भवन्तमेव दृष्टवान्। इतोपि अन्यद् वित्तं किम् आवश्यकं? वयं वित्तं सर्वं प्राप्नुमः एव। वित्तम् अद्राक्ष्म भवन्तं वयं दृष्टवन्तः। वित्तं लप्स्यामहे चेत् जीविष्यामो यावदीशिष्यसि त्वं। तत्र सः वदति भवान् यावत् कालम् इच्छति तावत् पर्यन्तमेव वयं जीवनं कुर्मः। अस्माकं जीवितस्यापि भवतः हस्ते एव कार्यमस्ति। द्वितीयः अर्थः भवतः अपि किञ्चित् सीमा अस्ति। भवान् अपि यमपदे शाश्वतरूपेण उपवेष्टुं न शक्नोति। अतः वरस्तु मे वरणीयः स एव, मह्यम् अन्यत् किमपि नापेक्षितम्। भवादृशान् देवान् दृष्ट्वा एवम् अल्पमल्पं लौकिकं वरं न इच्छामि। अल्पं जीवितं दृष्ट्वा कः इच्छां करोति? अतः सः वदति अजीर्यताम् अमृतानाम् उपेत्य जीर्यन्मर्त्यः वधस्थः प्रजानन् अभिध्यायन् वर्णरति प्रमोदान् अतिदीर्घे जीविते को रमेत। अजीर्यताम् अमृतानां देवानां समीपम् आगत्य। भवन्तः कीदृशाः सन्ति देवाः? अजीर्यन्तः। भवतां जरा नास्ति, मरणं नास्ति, अमृताः सन्ति भवन्तः। कः प्राप्नोति? जीर्यन्मर्त्यः वयोहानिम् अप्राप्नुवताम् अमृतानां सकाशम् उपेत्य आत्मनः उत्कृष्टं प्रयोजनान्तरं प्राप्तव्यं तेभ्यः। तत् प्रजानन् जरामरणवान् मनुष्यः। तस्य विशेषणं वदति क्वधस्थः। कुः इत्युक्ते पृथिवी इत्यर्थः। पृथिवी अधस्य अन्तरिक्षादि लोकापेक्षया अधः। तत्र यः तिष्ठति सः क्वधस्थः। भूमौ यः तिष्ठति इति अर्थः। भूमेऽपि अधः अन्तरिक्षादि लोकानाम् अधः विद्यमानः जनः प्रजानन् अभिध्यायन् वर्णरति प्रमोदान्। एवम् अविवेकिभिः प्रार्थनीयं पुनीते। अविवेकिनः एव एतत् सर्वं पृच्छन्ति। अप्सरः प्रमुखान् वर्णरति प्रमोदान् अनवस्थितरूपतया अभिध्यायन्। ये सर्वं भाष्यपङ्क्तिः। केवलम् एकवारम् अस्मभ्यं दर्शयितुम् अहं स्थापितवान्। यथावत् अतिदीर्घे जीविते को विवेकी रमेत। सर्वोऽपि जनः उपरि उपरि एव बुभूषति। सर्वे कीदृशम् इच्छन्ति इत्युक्ते उपरि उपरि एव गन्तुम् इच्छति। कोऽपि अधः अधः गन्तुम् इन्द्रियाणां नाशं कृत्वा अधः गत्वा पुनर्जीवितं प्राप्तुम् अहं न इच्छामि। एतादृशम् अप्राप्यं सुवर्णम् अवसरं प्राप्य अहम् एतत् त्यक्तुं न सिद्धः इति सः वदति। यस्मिन्निदं विचिकित्सन्ति मृत्यो यत् साम्पराये महति ब्रूहि नस्तत् योऽयं वरो गूढम् अनुप्रविष्टो नान्यं तस्मान् नचिकेता वृणीते। सः सिद्धः निर्णयं कृतवान्। नचिकेताः अन्यं वरं न वृणीते। यस्मिन्निदं विचिकित्सन्ति मृत्यो साम्पराय विद्या इति विद्या अस्ति। साम्परायः इत्युक्ते परलोकविषयः। परलोकविषये यस्मिन् महत् प्रयोजननिमित्ते आत्मनो निर्णयविज्ञानम् अस्ति तत् कथं वयं त्यक्तुं शक्नुमः? तत् कथय अस्मान्। यतः योऽयं प्रकृतः आत्मविषयः सः गूढम् अनुप्रविष्टः दुर्विवेचनं प्राप्तः अस्ति। अतः तस्मात् वरात् अन्यं वरम् अविवेकिभिः प्रार्थनीयं नचिकेता न वृणीते। मनसापि इति भाष्ये लिखितवान्। सः मनसापि तद् प्रार्थयितुं न सिद्धः। सः एकत्र भाष्ये वदति काकदन्त परीक्षणमिव अस्ति एतत्। काकस्य दन्ताः न सन्ति। अतः एतस्य लोकस्य स्थितिः अपि तादृशी अस्ति इति सः वदति। अतः मम अन्यत् किमपि न आवश्यकं। साम्पराय विद्या परलोकगमन विद्या तां भवान् मां बोधयतु। स्वनिर्णये एवं दृढतया विद्यमानं नचिकेतसं दृष्ट्वा अतीव प्रसन्नः यमः अग्रिम इदानीम् अत्र प्रथमा वल्ली संपूर्णतया अत्र यमस्य पुरतः दृढरूपेण स्थितः नचिकेताः केवलम् आत्मज्ञानमेव प्रार्थयते। गूढम् अनुप्रविष्टं ज्ञानमेव सः प्रार्थयते।
अन्ते यमः वदति त्वादृङ्नो भूयान् नचिकेतः पृष्ट भवादृशः भवेत् पृष्ट इति यमस्य सर्टिफिकेट् सः प्राप्नोति। मम अन्यत् किमपि न आवश्यकम् इति वक्ता हठकर्ता दुर्लभः अस्ति। भवतः कृते मम अभिनन्दनानि, भवान् शृङ्खामेतां गृह्णातु, एक लघु टेस्ट् अपि कृतवान्, भवान् एव स्थापयतु इति नचिकेताः प्रत्यर्पयति। नान्यं चस्मान् नचिकेता वृणीते, मम भवतः कुत्सिता कर्मगतिरपि मास्तु, भवतः मालापि मास्तु, मम अपेक्षितं केवलं एतत् ज्ञानमेव इति। एतस्य अटेन्शन् कुत्रापि डैवर्ट् कर्तुं शक्यते वा इति देवता पश्यति। अस्मिन् तादृशी योग्यता अस्ति वा इति परीक्षते। अतः तादृशीम् एकाम्, एतद् अस्माकं कार्यकर्तॄणां कृतेपि एषः विषयः अन्वेति, अस्माकं जीवनेपि कार्यसम्बन्धेपि एषः विषयः अस्ति। अतः तादृश सन्दर्भे नचिकेताः किं पृष्टवान् इत्येव अस्य प्रथमाध्यायस्य प्रथमा वल्ली समाप्ता, अनेन श्लोकेन समाप्ता। अग्रिमम् इदानीम् अत्र अध्यायद्वयमस्ति आहत्य कठोपनिषदि। प्रति अध्यायं वल्लीत्रयमस्ति, आहत्य 6 वल्यः सन्ति। तत्र मुख्यतया नचिकेत विद्या वयं दृष्टवन्तः। द्वितीयाध्याये अङ्गुष्ठमात्र पुरुष विद्या इति काचित् विद्या अपि अस्ति। तस्यापि हृदय स्थानं हार्दाकाश विषये वर्णयति। एवं साम्पराय विद्या, मुख्यतया एतद् विषयद्वयम् अस्याः उपनिषदः मुख्यभूतं कार्यमस्ति। श्वः एकदिनम् अवशिष्टम्, आहत्य एकं एतत् कृत्वा श्वः वक्तुं परिश्रमं कुर्मः। अद्य वयम् अत्र स्थगयामः। कश्चित् प्रश्नः अस्ति चेत् भवितुमर्हति।